प्रातरग्निं प्रातरिन्द्रं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विनाः प्रातर्भगं भूषणं ब्रह्मणस्पतिं प्रातः सोममुदरुद्रं हुवेम प्रातर्जितं भगमुग्रं हुवेम वयं पुत्रमदिते यो विधर्ता आद्रश्चिद्यं मन्यमानस्तुरः भगप्रणेतर्भगसत्यराधो भगेमा धियमुदगाददन्नः भगप्रणो जनयगो विरश्वैर्भगप्रणिर्भिर्वन्तस्यामा उदेदानीं भगवन्तस्यामोत प्रपित्व उदमध्ये उदोदिता भगवन् सूर्यस्य वयं देवानां सुमतौ स्यामा भग एव भगवान् अस्तु देवास्तेन वयं भगवन्तस्यामा तन्त्वा भग सर्व यज्ञो हवीति सनो भगपुर एता भवेह मुदगादमी कञ्चते अनन्तमन्यदृशदस्य पादः कृष्णमन्यद्धरितश्चम्भरन्ति अद्यादेवा उदिता सूर्यस्य निरंहसः प्रपिता निरवस्यात् तन्नो मित्रो वरुणो मामहन्तामनुतिष्ठन्तु पृथिवी उदग्ध्यौः अग्निमीरे पुरोहितं यज्ञस्य देवमित्रिदम् होतारं रत्नधातमम् अग्निस्पूर्वेभिर्षिभिर्यो नूतनैरुता स देवान् एह वक्ष्यति अग्निना आरयिमश्नवत्पोषमेव दिवे दिवे यशसं वीरवत्तमम् अग्नेयं यज्ञमध्वरं विश्वतः परिभूरसि स इद्देवेषु अच्छति अग्निर्होता कविक्रतुः सत्यश्चित्रश्रवस्तमः देवो देवेभिरागमता यदङ्गदाशुषे त्वमग्ने भद्रं करिष्यसि तवेतत्सत्यमङ्गिरः उपत्वाग्ने दिवे दिवे दोषावस्तर्भिया वयं नमो भरन्त एमसि राजन्तमध्वराणां गोपामृतस्य दिव्यं वर्धमानं स्वेदमे सनः पिते